वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। वयम् अद्य सन्धीनाम् अभ्यासं कृत्वा ततः परम् अग्रे चरामः। प्रशांत महोदय, भवान् कृपया जष्ट्वसन्धेः नियमान् वदतु। पूर्ववर्णः पदान्ते क ख ग घ च छ ज झ ट ठ ड ढ वर्गीयव्यञ्जनानि इति वक्तुं शक्नुमः। अनुनासिकान् विहाय वर्गीयव्यञ्जनानि झटिति वक्तव्यं चेत् अनुनासिकान् विहाय वर्गीयव्यञ्जनानि। अनुनासिका विहाय वर्गीयव्यञ्जनानि परवर्णः स्वरः मृदु चेत् आदेशः भवति। क ख ग घ स्थाने ग भवति। च छ ज झ स्थाने ज भवति। ट ठ ड ढ स्थाने अंग। then त थ द ध ड ट and then प फ ब भ स्थाने ब भवति। श स्थाने ड भवति। सो वर्गीयव्यञ्जनानि यमगणनां विहाय वर्गीयव्यञ्जनानि पूर्ववर्णस्य स्थाने परवर्णस्य स्थाने स्वराः मृदुव्यञ्जनानि सन्ति चेत् तत्तद्वर्गस्य तृतीयवर्णः आदेशः भवति। जश् ज ब ग ड दश् इति जश् प्रत्याहारे ये वर्णाः सन्ति तेषाम् आदेशः भवति। पदान्ते षकारः अस्ति चेत् तस्य स्थाने डकारः भवति। एतत् एव जस्त्वसन्धेः नियमः। अस्तु, लक्ष्मी महोदय, पूर्ववर्ण वा परवर्ण वा सकार या तवर्गस्य योगे शकार या चवर्गस्य संबंधे आदेशः शकार या चवर्गः भवति। अपवादः शकार अधिकं तवर्ग स्तुत्वं न भवति। उत्तमं। सकार तवर्गस्य शकार च वर्गाभ्यां योगे शकार च वर्गस्य आदेशः भवति। उत्तमं। शकारात् परं त वर्गः अस्ति चेत् स्तुत्वं न भवति। उत्तमम्। इदानीं हर्षा महोदय, ष्टुत्वसन्धेः नियमान् वदतु। महोदय न श्रूयते। आम् आम्। सकार तवर्ग योगे शकार टवर्ग योगात् वर्गाभ्यां योगे शकार टवर्ग आदेशः क्रमशः भवति। एंड अपवादः तकारस्य पूर्ववर्ण तकार वर्गस्य तवर्गस्य पूर्ववर्णः शकार परे भवति चेत् ष्टुत्वं न भवति। द्वितीय अपवाद पदान्ते टकार टवर्ग अस्ति चेत् परवर्ण स तकार वर्ग नाम नगर नवति नगरीन् विहाय अन्यत्र भवति चेत् ष्टुत्वं न भवति। उत्तमम्।
सकार त वर्गस्य षकार ट वर्गाभ्यां योगे षकार ट वर्गस्य आदेशः भवति। उत्तमम्। इदानीं प्रशान्त् महोदय कृपया अनुनासिकसन्धेः नियमान् वदतु। अनुनासिक संधि वर्गीय व्यंजनानि पदान्ते अधिकं वर्गीयव्यञ्जनानि पदान्ते वर्गीय व्यंजनानि अधिकं ञम् अनुनासिकः आदेशः भवति अङ्ग ञ ण न म। सो पूर्ववर्णस्य स्थाने वर्गीयव्यञ्जनानि परवर्णस्य स्थाने अनुनासिकवर्णाः सन्ति चेत् क्रमशः तत्तद्वर्गस्य अनुनासिकवर्णस्य आदेशः भवति। इत्युक्ते पञ्चमस्तम्भस्य ये वर्णाः सन्ति तेषाम् आदेशः भवति। एतत् अनुनासिकसन्धेः नियमः। एतत् प्रत्यय अनुनासिके परे तु नित्यं भवति, अन्यथा एतत् विकल्पेन भवति। प्रत्ययम् अयं मात्रम् इत्यादिषु प्रकृतिप्रत्ययः अस्ति चेत् तत्र नित्यं भवति, अन्यत्र विकल्पेन अस्माकं विवक्षया भवति। इदानीं लक्ष्मी महोदय परसवर्णसन्धेः नियमं वदतु। परसवर्णसन्धेः चतुर्नियमाः सन्ति। प्रथमनियमः अनुस्वरः अधिकं वर्गीयव्यञ्जनानि आदेशः तत्तत् वर्गस्य पञ्चमः वर्णः भवति। द्वितीय अनुस्वरस्य परे यवल भवति चेत् अनुनासिक यवल आदेशः भवति। तृतीय त त ध ध अधिकं ल भवति चेत् आदेशः अपि ल भवति। चतुर्थी नकारस्य अधिकं लकार भवति चेत् लकारस्य अनुनासिकः भवति। कदा नित्यं भवति, कदा विकल्पेन भवति? पदान्ते नित्यं पदान्ते विकल्पं भवति, पदमध्ये नित्यं भवति। दिस् यवल आदेश पदान्ते भवति वा अपदान्ते भवति वा? पदान्ते एव भवति। पदान्ते एव भवति। सो अत्र विकल्पेन एव भवति। सो पूर्ववर्णस्य स्थाने अनुस्वारः, परवर्णस्य स्थाने वर्गीयव्यञ्जनमस्ति चेत् क्रमशः अनुस्वारस्य स्थाने तत्तत् वर्गस्य पञ्चमवर्णः आदेशः भवति। एतत् अपदान्ते इत्युक्ते पदस्य मध्ये भवति चेत् नित्यं भवति, पदस्य अन्ते भवति चेत् विकल्पेन अस्माकं विवक्षायां भवति। किन्तु उच्चारणसमये कर्तव्यं। त्वं करोषि इत्युक्ते अत्र पदमध्ये एव अनुस्वारः अस्ति, अत्र विकल्पेन वयं सन्धिकार्यं विकल्पेन कर्तुं शक्नुमः। किन्तु झटिति वयं वाक्यं वदामः चेत् तत्र परसवर्णसन्धेः उच्चारणं तस्य त्वं करोषि इति एव भवति। त्वं करोषि इति यत्र अवधानमस्ति तत्र न आवश्यकम् उच्चारणं, किन्तु झटिति वदामः चेत् त्वं करोषि इति एव वक्तव्यम्। अनन्तरम् अनुस्वारात् अनन्तरं यवल अस्ति चेत् क्रमशः यवलनाम् अनुनासिक यवलनाम् आदेशः भवति। अन्यत् पूर्ववर्णस्य स्थाने त वर्गः, परवर्णस्य स्थाने लकारः अस्ति चेत् पूर्ववर्णस्य स्थाने लकारादेशः भवति, नकारः अस्ति चेत् अनुनासिकलकारस्य आदेशः भवति। इदानीं वयम् अनुस्वारसन्धेः नियमान् पश्यामः। अत्र एतद् वयं सर्वे जानीमः एव। इदानीं पश्यामः। अखिला महोदय अस्ति वा? आं महोदय। वदतु। प्रथमं नियमम् अनुस्वारसन्धिविषये नियमद्वयं वर्तते। सो अनुस्वारसन्धि and परसवर्णसन्धि, they always go together. So परसवर्ण cannot happen without अनुस्वारसन्धि. So प्रथमः नियमः अनुस्वारसन्धिः एव। ततः परं वयम् अनुस्वारं कथं प्राप्नुमः चेत् अनुस्वारसन्धिं कृत्वा एव वयम् अनुस्वारं प्राप्नुमः, पदमध्ये वा पदान्ते वा। तदनन्तरम् एव परसवर्णसन्धेः नियमः भवति। इदानीं पठतु महोदय कृपया। अनुस्वारसन्धिः पदान्ते मकार अधिकं हलन्तवर्ण
that gives the, we should put the dot. Anuswara, it becomes Anuswara. Anuswara. Makara Yeah. Anuswarayoho Bedaha Kaha. Janati va? चिन्ता नास्ति राजश्री महोदय भवती वदतु मकार अनुस्वारयोः भेदः कः उच्चारणसमये भेदः भवति इति मन्ये लेखनसमये अपि भवति मिम् इति लिखामः अनुस्वारः चेत् अग्रे बिन्दुः लिख्यते उच्चारणसमये मकारः एव उच्चारणं भवति म इति अनुस्वारः I don't know how to explain it. Just the expulsion of air along with satyam अनुनासिकः भवति उच्चारणस्य नासिका द्वे अपि नासिकायाः प्रयोगं द्वित्र अपि भवति मकारस्य अपि नासिकायाः प्रयोगः भवति एव किन्तु अत्र ओष्ठस्य अपि प्रयोगं भवति यदि म इति वदामः ओष्ठः अपि ओष्ठस्य संयोगः अपि भवति नासिकायाः प्रयोगः अपि भवति मकारस्य यदि म रामः इति वदामः तत्र the lips join together as well as the nasal sound also comes while pronouncing ma but इति यदि वदामः तत्र ओष्ठयोः प्रयोजनं न भवति so तादृशं न कर्तव्यं so far if you have been doing like this then that is wrong so इति यदि वदामः तत्र नासिकायाः प्रयोगः एव क्रियते न तु ओष्ठयोः तदेव भेदः so मकार अनुस्वारयोः भेदः तदेव लेखनसमये भेदः अस्ति तादृशम् उच्चारणसमये अपि भेदः अस्ति मकारः ओष्ठ नासिकासहितमुखस्य प्रयोगेन भवति किन्तु अनुस्वारः केवलं नासिकायाः प्रयोगः एव तत्र भवति तदेव भेदः अखिला महोदय इदानीं वदतु मकारात् अनन्तरं हल् अस्ति चेत् अनुस्वारः भवति उदाहरणं वदतु उदाहरणं रामम् आह्वयत् रामं ग्रामं गच्छति अत्र मकारात् परं हल् वर्णः अस्ति हल् इत्युक्ते के वर्णाः अल् इत्युक्ते all the consonants सर्वेषां व्यञ्जनानां समुदायः सत्यम् इदानीं मकारः अस्ति पूर्ववर्णस्य स्थाने मकारः परवर्णस्य स्थाने व्यञ्जनम् अस्ति इति कारणात् अत्र मकारस्य स्थाने ग्रामं गच्छति इति भवति ग्रामं गच्छति इति भवति मकारस्य अनुस्वार परिवर्तनम् अभवत् अनुस्वाररूपे परिवर्तनम् अभवत् किन्तु इदानीम् अन्ते वाक्यस्य अन्ते ग्रामम् इति अस्ति चेत् तत्र पूर्णरूपं मकारस्य रूपमेव लेखनीयं तादृशं ग्रामम् आह्वय परवर्णस्य स्थाने स्वरः अस्ति चेत् मकारः एव लेखनीयम् एतत् लेखननियमम् इति अपि वयं पठितवन्तः एतदेव अनुस्वारसन्धेः प्रथमः नियमः सो यत्र कुत्र हल् वर्णाः परवर्णस्य स्थाने हलि परे मकारस्य अनुस्वारः भवति इति वयं जानीमः द्वितीयं नियमम् अपदान्ते भवति अपदान्ते इत्युक्ते पदस्य मध्ये सो पदस्य मध्ये एव भवति बहुत्र एतद् भवति किन्तु we can see this in the declension as well as in the conjugation यदि विभक्तिरूपाणां निष्पत्तिः अथवा धातुरूपाणां निष्पत्तिः भवति तस्मिन् समये अन्तर्भागरूपेण एतद् भवति एव किन्तु अस्माभिः न ज्ञायते यदि वयं पाणिनीयव्याकरणं पठामः तस्मिन् समये एव वयम् एतत् we can appreciate this sandhi only if we read if we enter into the derivation of the verb or a noun vibhakti form at that time only we can understand this sandhi fully idanim niyama rupena pashyamah rajashri mहोदय कृपया पठतु अपदान्ते अनुस्वार सन्धिः नकारः अथवा मकारः प्लस हल व्यंजन जल झल जल
Jal ityukte जल् इत्युक्ते के वर्णाः जबगडदश् जब jabai gadadash jabagadash झबै गडदश् जबगडदश् कप चट थव कपै शशसर् हल् mridu vyanjanani. हा मृदुव्यञ्जनम् इति वयं वक्तुं न शक्नुमः किमर्थम् इत्युक्ते ञमगणनाम् अत्र नास्ति अनुनासिकाः नास्ति हय वर ल एते अपि नास्ति सो इत्युक्ते जल् इत्युक्ते वर्ग प्रथमाः द्वितीय तृतीय चतुर्थाः तदनन्तरं स श ष हल् ह सो एतेषां ग्रहणमेव झल् इति प्रत्याहारे भवति इत्युक्ते वर्ग प्रथमः द्वितीयः तृतीयः चतुर्थः देन् स ष स ह सो एते पदमध्ये अग्रे भवन्ति चेत् तत्र नकारस्य मकारस्य अपि अनुस्वारः भवेत् अवगतं वा आम् महोदय अस्तु इदानीम् एकम् उदाहरणं पश्यामः एकनिमिषम् This part, could you explain again, like what you have just explained after the example? सो पदान्ते नकारः पदान्ते नास्ति पदमध्ये नकारः अथवा मकारः when it is followed by a झल् वर्ण झल् इत्युक्ते वर्ग प्रथमः द्वितीयः तृतीयः चतुर्थः श स ष ह एते एव झल् प्रत्याहारे अन्तर्भवन्ति सो एते अग्रे भवन्ति चेत् तत्र नकारस्य अथवा मकारस्य अनुस्वारः भवति एतत् नियमः पदमध्ये भवति सो के न सन्ति इत्युक्ते अनुनासिकाः न सन्ति हय वर ल ते न सन्ति झल् प्रत्याहारे सो they are not found in the they are generally not found in the पदमध्ये so other than this if any of these are found then नकारस्य अथवा मकारस्य अनुनासिकः भवेत् उदाहरणम् एकनिमिषम् पयस् पयस् इति शब्दं स्वीकुर्मः अत्र पयः पयसि पयांसि इति प्रथमा एकवचने भवति पयांसि इति यदि पश्यामः एतत् दिस् इस् इन् द process of the formation of the word payamsi prathama ekavachanam tatra in the derivation of the word payamsi itself we see this happening so atra pashyantu payas so don't worry about the other sutras let us go to the last one this nascha padantasya jhali this is a second rule of the anuswara santi atra pashyamah chet payan plus is plus e so agre padam agre this c is the C it becomes C later so nakarat param sakarah asti sakarah jal varnah so nakarasya sthane anuswarah bhavati payamsi iti bhavati so this is one example where this is happening in the middle of the formation of the word payamsi so this is happening mostly in all sakaranta shabdas payamsi then यशांसि यशांसि मनांसि विद्वान् विद्वांसौ विद्वांसः तत्रापि भवति how to search this so विद्वान् विद्वांसौ विद्वांसः तत्रापि भवति बहुत्र सकारान्तपदेषु एतादृशं भवति so this is one example then makarasya उदाहरणार्थं मकारः अपि आक्रम्स्यते इति एकम् उदाहरणं पुस्तके दत्तमस्ति आक्रम् प्लस् यते so it is in the formation of the word आक्रम्स्यते which is a तिङन्ता so अत्र मकारः अस्ति मकारात् परं सकारः अस्ति so मकारस्य स्थाने अनुस्वारः भवति आक्रम्स्यते यते इति भवति so this is the apadanta rule for anuswara
So if you see anuswara in between, in the middle of a word, it is because of this rule. When it is followed by nakara and makara, and when it is when the word is nakara or makara followed by jal, it gets replaced by anuswara. So wherever if you see anuswara in the middle of a word, it is because of this rule, apadanta rule. It can be either nakara or makara. So bahutra etat dhatu rupeshu etat bahutra bhavati. Dhatu rupeshu tadrusham sakaranta sabdeshu api etadrusham bhavati. स्पष्टं वा? अग्रे किञ्चित् अभ्यासं कुर्मः, तदा सम्यक् तिष्ठति मनसि. इदानीं राजश्री महोदय आरम्भं करोतु. अत्र केवलम् अनुस्वारसन्धेः अनुस्वारसन्धीनाम् अभ्यासं नास्ति, सर्वेषां सन्धीनाम् अभ्यासः अत्र अस्ति. कृपया करोतु. विद्युत् दीपः, पूर्ववर्णः कः, परवर्णः कः? पूर्ववर्णः तकारः, परवर्णः दकारः. जष्ट्वसन्धि भवति वा? जष्ट्वसन्धि, पूर्ववर्णस्य तकारः, तदनन्तरं मृदुव्यञ्जनं द इति मृदुव्यञ्जनम् अस्ति इति कारणात् तत्र वर्गतृतीयस्य आदेशः भवति विद्युद्दीपः. अग्रिममपि करोतु. शिरः भागः, शिरोभागः. नियमं वदतु. विसर्ग उकारादेशः, तत्परं गुणम्. विसर्गस्य उकारादेशः गुणः. पूर्ववर्णस्य स्थाने कः अस्ति? अकारः. परवर्णस्य स्थाने विसर्गात् पूर्वम् अकारः, विसर्गात् परं मृदुव्यञ्जनं. शिरोभागः. शिरोभागः. विसर्गस्य उत्वं गुणं द्वे अपि भवति. उत्तमम्. अग्रे प्रशान्त महोदय. सत् नियमः, त प्लस ई. पूर्ववर्णः तकारः, परवर्णः नकारः. So if you see anunasika varna at the beginning of the next word, then immediately the possibility is jatiti, you can say the possibility that it can be anunasika. If you see anunasika varna, there is more possibility that it can be anunasika sandhi. Anunasika sandhehe niyamah kaha? पूर्ववर्णस्य स्थाने वर्गीयव्यञ्जनानि, परवर्णस्य स्थाने अनुनासिकः न्यमङणनम् इति अस्ति चेत् क्रमशः अनुनासिकवर्णस्य आदेशः भवति. इदानीं किं भवति? किं भवति? सन्नियमः. उत्तमं. ततः पूर्वम् अनुनासिकसन्धेः पूर्वम् एकः सन्धिः भवति. तत् किम्? Could it be just then tatha datha na would be? So तकारः पूर्ववर्णस्य स्थाने तकारः, परवर्णस्य स्थाने नकारः. नकारः अनुनासिकवर्णः इति सत्यं. तद् मृदुव्यञ्जनमपि. वर्गीयव्यञ्जनात् परं मृदुव्यञ्जनमस्ति चेत् कः सन्धिः? वर्गीयव्यञ्जनं परवर्णः मृदुवर्णः चेत् तत् वर्गस्य तृतीयवर्णः आदेशः भवति. सो जष्ट्वसन्धिः प्रथमं भवति. प्रथमं सद् नियमः इति भवति, तदनन्तरं सन्नियमः इति भवति. सो अत्र सन्धिद्वयं जष्ट्वम् अनुनासिकसन्धिः. अग्रिमं. Can you show the niyama for anunasika once again? वर्गीयव्यञ्जनानि परवर्णस्य स्थाने अनुनासिकः अस्ति चेत् तद्वर्गस्य अनुनासिकवर्णस्य आदेशः भवति. दकारः
दकारात् परं नकारः, सो दकारस्य स्थाने नकारः, सन् नियमः इति भवति। न्यम् इत्युक्ते अनुनासिक वा? हा, न्यम् इत्युक्ते न्यमगणनम् इति, अच्छा। न्यमगणनम् अनुनासिक वर्गपञ्चमानां प्रत्याहारः न्यम् इत्येता क्रियते। अस्तु। अग्रिमं महोदय। आनन्दः no it would be पूर्ववर्णः कः? आनन्दः आनन्दः पूर्ववर्णः अनुनासिका then अनुस्वारः, पूर्ववर्णः अनुस्वारः, swara and then it परवर्णः वर्गीयव्यञ्जनं। कः सन्धिः? name I'm not able to परसवर्णसन्धिः भवति। परसवर्ण। सो आनन्दः इति वयं कोशे पश्यामः चेत्, सो अत्र वयं जानीमः परसवर्णसन्धेः पूर्वम् अनुस्वारसन्धिः भवति एव। अत्र पदान्ते अस्ति वा पदमध्ये अस्ति वा? पदान्ते। अपदान्ते। आनन्द इति द्वेपि पदं नास्ति। सत् नियमः शिरः भागः इति एते पदं शिरः भागः द्वे अपि पदे एव। आणं दः इति द्वे अपि पदं नास्ति, अत्र पदस्य मध्ये एव भवति। सो वाट् इस् द रूल् विच् वुड् हाव् हेपेन्ड् फार् दिस् अनुस्वारा टु कम्? लक्ष्मी महोदय भवती वदति वा? पदमध्ये नित्यम् अस्ति, पदान्ते विकल्पेन अस्ति। विकल्पेन भवति। सो अत्र आनम् इति अनुस्वारः दृश्यते। कथम् अनुस्वारः प्राप्तम्? किन्तु अनुस्वारस्य परे वर्गीयव्यञ्जनं द अस्ति, दकारस्य अनुनासिका नकार अस्ति। भवती यद् वदति तद् परसवर्णसन्धेः नियमः खलु। अहं किं पृच्छामि इत्युक्ते आणम् इति अस्ति खलु, नकारात् परम् अनुस्वारः अस्ति, सः अनुस्वारः कथं प्राप्तः? इदानीं वयम् अनुस्वारसन्धेः नियमं दृष्टवन्तः खलु। अपदान्ते नकारः अथवा मकारः अस्ति चेत् तदनन्तरं झल् इति वर्णाः त इति झल् प्रत्याहारे अस्ति, अतः अनुस्वारः प्राप्तः। सो इफ् यु सी अनुस्वारा, it can be only because of these two rules. That anuswara gets converted to parasavarna because of the parasavarna sandhi. But if you see anuswara, but the purvavarna can be nakara or makara, can be anything. In the first rule of anuswara, it is ma, it deals only with the padanta makara, whereas the second rule of anuswara deals with na as well as ma followed by jhal. So atra yatkimapi bhavitum arhati. So anandaha iti nand iti dhatu, nand. सो अत्र नकारः अस्ति, नकारात् परं दकारः अस्ति इति कारणात् नकारः अनुस्वारः अभवत्। इदानीम् अवगच्छति वा? दिस् नन्दः, आ इति उपसर्गं, तदनन्तरं नन्द इति धातु। अत्र नकारस्य अनुस्वारसन्धेः द्वितीयनियमात् अभवत्, तदनन्तरं दट् अनुस्वार वन्स् अगेन् बिकम् नकार बिकास् आफ् द परसवर्णसन्धि। क्लेशः अस्ति वा अवगमने? Can you tell it in English? It's going over my head. अस्तु। सो इदानीम् आनन्दः इति अस्ति। अत्र वयं गतवर्गे दृष्टवन्तः आनन्दः अनुस्वारः अस्ति, अनुस्वारात् the pada ending is anuswara, then it is followed by the. So अत्र परसवर्णस्य नियमः अस्ति, अनुस्वारा when followed by a वर्गीय व्यञ्जनम्, it gets converted to the वर्ग पंचमा. So the na anandaha iti bhavati, which is the rule of parasavarna. But one thing which we have to remember is wherever parasavarna happens, before that anuswara has already happened. Only after anuswara you can get the parasavarna.
whether it is padanta or apadanta, tvam karoshi ityasya tvam ityasya makaraha first becomes anuswara, then only it becomes tvam karoshi in case of padanta. In apadanta rule also, before parasavarna can happen, before that anuswara sandhi has taken place. But अत्र क्लेशः भवति अवगमने. किमर्थम् इत्युक्ते आ प्लस नन्द, अत्र व्युत्पत्तिं पश्यन्तु. आङ् आङ् इति उपसर्गः, नन्द इति धातु, तदनन्तरं घै इति प्रत्ययः. सो दिस् नन्द इति धातु अत्र नकारः अस्ति, नकारात् परं दकारः अस्ति. एस् पर् द रूल् आफ् सेकेण्ड् रूल् आफ् अनुस्वार सन्धि, nakara when followed by jhal, ध is a jhal varna. So nakara has become anuswara. Okay, understood. So that anuswara you see here, that anuswara once again when it comes with dha, it becomes anandaha, parasavarna. Okay. So that this example is not given much because of this, because it is difficult to understand. Mostly it will be, if you see anuswara in between, in the middle of the word, it is because of the anuswara sandhi rule 2. Wherever you see, because there is only one sutram which says padamadhya anuswara. When you see anuswara in the middle of a word, it is because of this rule. Nakara or makara followed by jhal becomes anuswara. This anuswara then undergoes parasavarna. लक्ष्मी महोदय भवती अग्रिमं करोतु. आं महोदय. वृहत् प्लस् नला, प्रथमं जष्ट्वं भवति. वृहत् नला पदान्ते वर्गीयव्यञ्जनम् अधिकं मृदुव्यञ्जनं. तदनन्तरं वृहन्नला अनुनासिकसन्धिः भवति. वर्गीयव्यञ्जनं, पदान्ते वर्गीयव्यञ्जनम् अधिकं अनुनासिका. उत्तमम्. So vargiya vyanjanam followed by mrudu vyanjanam jashtvam. So vargiya vyanjanam followed by anunasika sandhihi bhavati. Uttamam. अग्रिमं निह अधिकं विघ्नः, विसर्गस्य रेफा भवति. इच् अधिकं अश् इत्युक्ते निर्विघ्नः भवति. निर्विघ्नः. उत्तमम्. हर्षा महोदय अग्रिमम्. आं महोदय. सम अधिकं धी. So it's धी, so अनुस्वार संधि प्रथमं भवति. सम धी and then परसवर्णः संधिः भवति. तथा दधना, so नकार भवति. संधि सन्धिः. उत्तमम्. अत्र नित्यं भवति वा विकल्पेन भवति वा? नित्यं भवति. इट्स् पदमध्ये. पदमध्ये अस्ति, अतः नित्यं भवति. उत्तमम्. अग्रिममपि अंकितः. So anuswara is there and kita. So kavargasya panchamam varna angasti, so ankita. And it's a pada madhye, so nityam bhavati. नित्यं भवति. परसवर्ण सन्धिः. अत्र अम् इति अनुस्वार सन्धि रूपेण एव प्राप्तम्. अत्र अङ्गयति इत्यपि धातुः अस्ति. तत्र पश्यामः चेत् अङ्क् तत्र अत्र नास्ति. प्रयोगे अत्रापि नकारः अस्ति, तदेव that got converted to makara. अग्रिमम् अखिला महोदय. तत् प्लस जनः, this will be Jashtvam Sajjanah, Sad Janah. Then the also becomes J, so Sajjanah. The J will be Shutvam. Shutvam. Uttamam. Pratamam Jashtvam, तदनन्तरं Shutvam भवति. Mahoday, I have one question for the Ankitaha, Nanam plus Daha and all that. See,
See, we can intuitively always find out that it is Sankitaha and always say Anuswaras. Sorry, Paravarna Sandhi. Satyam. But how do we identify Anuswara? So I think when An is there as Anuswara, always the Makara, so we write the Anuswara as it. Oh no, We I can don't guess like understand that. the question. I don't understand the question. Mahodaya, you are Hmm. saying Anuswara San. Okay, so the rule is Paravarna happens only after Anuswara. Satyam. Parasavarna. Okay, I got it, Mahodaya. Thanks. Oh, अस्तु. Okay, I got it. सो अत्र धातुरूप व्युत्पत्तिसमये एव वयम् अवगन्तुं शक्नुमः. इदानीं पूर्णतया वयम् अवगन्तुं न शक्नुमः. पुस्तके अपि उदाहरणानि न दत्तानि. Because it is difficult to understand. But whatever the nityam, parasavarnasandhi nityam iti dattamasti खलु तत् सर्वमपि एतत् नियमेन एव भवति. अनुस्वारसन्धेः अनन्तरमेव परसवर्णसन्धिः भवति. केषुचित् स्थलेषु वयम् अवगन्तुं शक्नुमः. इदानीं पश्यन्तु आनन्दः नन्द् इति धातु. नन्द् इत्युक्ते टु गेट् हैप्पी, रैट्? We can understand this part intuitively when नन्द् इति धातु. नन्द् इत्युक्ते किं? टु प्रास्पर, टु आनन्दम्, आनन्द. So नन्द् becomes आनन्द. So nand, this nakara gets converted to anuswara, then the anuswara once again gets converted to nakara. So that's why I told you we cannot appreciate this anuswara sandhi rule 2 now. Definitely not possible. We can understand it only if we study the Paniniya Vyakaranam यदा पश्यामः तदा एव पूर्णरूपेण वयम् अवगन्तुं शक्नुमः. अग्रिमं करोतु. सिम प्लस अह. सिंहः only. सिंहः. उत्तमम्. अत्र अपदान्त अनुस्वारसन्धिः अभवत्. सो अत्र किमर्थं परसवर्णसन्धिः न भवति? अनुस्वारात् अनन्तरं हकारः अस्ति. अनुस्वारात् अनन्तरम् अस्ति चेत् परसवर्णसन्धिः भवति खलु. किमर्थम् अत्र परसवर्णसन्धिः न भवति? सो परसवर्णस्य नियमान् पश्यतु. अत्र वर्गीयव्यञ्जनानि क चु टु त प सर्वे, देन् यव ल यै इति प्रत्याहारे ये सन्ति तेषां ग्रहणमेव भवति. सो यै प्रत्याहारे ह नास्ति. ह इस् नाट् अन् पार्ट् आफ् द रूल्. सो यै इति उक्ते य आरभ्य इ पर्यन्तं ये वर्णाः सन्ति तेषां ग्रहणमेव भवति. सो ह इस् नाट् इन्क्लूडेड् and sa sh sa they are not included. So even with these if anuswara sandhi happens, further parasavarna will not happen. That is why simmaha amshaha yadi tatra parasavarna sandhi na drishyate. The reason for this is parasavarna is something to do with the savarna, right? Savarna grahanam ha. So if you see the savarnas, vargiya vyanjanas have savarnas to each other. In ka varga, ka kha ga ga nga, all are savarnas to each other. Tadrishameva cha ta ta pa, and yavala have the corresponding yavala. But repaha, hakaraha, sa sha sa, they don't have the parasavarna. So that's why the parasavarna don't happen with them. So atra ha asti. There is no counter savarna part for her. So atra parasavarna sandhi na bhavati. So simmaha iti. So I was searching for the vyutpatti of simma. Tara pashyantu. Sinchati tejaha pasushu iti. So atra sinchati iti asti. If you take the sinchati verb, then you will get the makara there.
सिञ्च् धातुषु अत्र सिञ्च् इति नकारः आगच्छति कुत्रचित् मध्ये तदनन्तरं that gets converted to makara and then once again gets converted to ञकार परसवर्ण अत्रापि भवति सो सिञ्च् तदर्थमेव अत्र सिंहः इति भवति सो अत्र कुत्रचित् भवति एव अनुस्वारसन्धिः मध्ये भवति किन्तु वयं ज्ञातुं न शक्नुमः we cannot predict whether it is a nakara or nakara at this level. It can be either nakara or makara. So यत्र कुत्र अनुस्वारः पश्यामः तत्र अनुस्वारसन्धिः अभवत् पदमध्ये इति वयं जानीमः तदेव अलम् इदानीम् अग्रे राजश्री महोदय. So if you see any word with the anuswaram, we have to write anuswara, is it? Anuswara sandhi? So अनुस्वारसन्धिः भवति तदनन्तरं परसवर्णसन्धेः नियमः इत्युक्ते सवर्णाः अस्ति चेत् परसवर्णसन्धिः भवति नो चेत् न भवति. एक्साम्पल् सिंहः आनन्दः अभवत् सन्धिः अभवत् किन्तु सिंहः न अभवत् अनुस्वारस्य परिवर्तनं न अभवत्. किमर्थम् इत्युक्ते हकारस्य सवर्णः नास्ति. अवगतं वा? झल् इत्युक्ते एक्सेप्ट् हयवर हयवर झल् इत्युक्ते we have to be careful between झल् and यै. झल् इत्युक्ते अत्र नियमगणना अपि नास्ति किन्तु स श श अस्ति. Oh God, it's so confusing. So leave that. So let's not worry about that. Idanim pashyantu. So I think the rule 2 was covered in the class, right? Yes. अत्र झल् इति अस्ति चेत् भवति. झल् इति that is the easiest way to remember is if you remember the Maheshwara Sutra we can remember. Otherwise it is difficult to remember. Even I get confused when I say like Varga Panchama, second, third and fourth. If you remember झल् then Jabagadash, Yamagananam, Jabagadash, Jhabai, Jhabai, Gadadash, Jabagadash, Kapa, Chatatav, Kapai, Shashasar. Iti Vayam झटिति स्वीकर्तुं शक्नुमः. अदर्वैस् it will be very difficult. महोदय क्लास वदतु. नो क्लास आरम्भं पूर्वे भवती अस्माकं माहेश्वरी सूत्राणि उच्चारणस्थानानि This was what I too was about to say. Before rental, we used to do it this one first and then go ahead. So yeah, we'll do that every, next week also. Next week onwards we'll start to do because the easiest way to remember is through this only. Jhabai tadrisham eva vayam avagantum shaknumaha. Otherwise, and especially in books and all, they'll say ushmanaha, antastaha and all. Totally it will be gone. Everything will be. Yes. Everything will evaporate. So I think every class arambham twice beside this it will get familiar. निश्चयेन कुर्मः. अग्रिम सप्ताहात् आरभ्य वयं कुर्मः. निश्चयेन. धन्यवाद. धन्यवादः. झल् इत्युक्ते पदमध्ये the niyamah is na and ma plus jhal, is it? Jhal. And Parasavarana is, if you are able to remember like Vargiya Vyanjana and Iyavala, then that is also fine. Whichever way makes you easy. Like for Parasavarana, if you can remember like when it is followed by Vargiya Vyanjana and Iyavala, if that is easy, then you can remember that. Otherwise, Yai, if you can remember, that is also fine. Mahodaya, this you showed the Anuswara rules, Padante and Padamadhye in a Word document. Is it also there in the Excel sheet, Mahodaya? I'll upload it. Today. After the class, I'll upload it. Okay. Okay, I have to do now. Dik plus Ambaraha. Kha and so I think Jashtvam will happen. Swaraha atava Mriduvyanjanam Paravarne. Purvavarne Kaka Gaga Vargiya Varga Chaturtam.
वर्गतृतीयस्य आदेशः भवति दिगम्बरः इति वर्गतृतीयस्य आदेशः भवति जष्टम् अग्रिमं just a minute. Jasva Sandhi, the first Purva Varnaha is all the Vargiya Vyanjana. No, Yamanganaam Vihaya Vargiya Vyanjana. Okay. Vak plus Danaha, Vag, it will become first Vag Danaha. And then Ga and the. Will that change? I don't know. Nothing is there. There is nothing beyond that. Vag Danaha eva. So atra Jashtva Sandhi eva. I might overthink and that happens. That is natural. Agrimam api karatu. You got two easy things. So akram plus yate. Akram yate. So akram plus yate. I think it is padante. Na padamadye. First the makara will change to makaraha anuswaram bhavati. Paravarnaha sakaraha vyanjanam asti. Ataha makaraha anuswaram bhavati. Akram. So that rule is for the padanta rule. Padamadye. पदमध्ये भवति सो इट्स् नाट् परवर्णः झल् इति द्रष्टव्यं हल् इति नास्ति व्यञ्जनं वा इति पश्यामः चेत् दट् इस् अ फस्ट् रूल् इन द सेकेण्ड् रूल् पदमध्ये मीन्स् इट् शुड् फॉलो झल् so sha sir is not there. Sha is there. Oh, jal has, is it? Jal. Oh yeah, sha. Jal. So sa sha sa. Okay. So then makaraha anuswaraha bhavati. So akramsyate. उत्तमं. तदनन्तरं परसवर्णः भवति वा? सकारः न भवति. उत्तमम्. अत्र सकारः न भवति. किमर्थम् इत्युक्ते सकारस्य परसवर्णः नास्ति. अत्र दोषः अस्ति कृपया. परसवर्णः न भवति. अनुस्वारसन्धिः एव. आक्रम्स्यते पदमध्ये मकारः फॉलोड बाय झल् सकारः सो मकारस्य अनुस्वारः भवति. तदनन्तरम् अनुस्वारात् अनन्तरं सकारः अस्ति. सकार इस् नाट् लैक् इन् परसवर्ण वर्गीय व्यञ्जना फॉलोड बाय यवल. सो अत्र सकारः तत्र न अन्तर्भवति इति कारणात् तत्र परसवर्णसन्धिः न भवति. उत्तमम्. काञ्चन महोदय. महोदय. One minute, निमिषं. So akram sayate it's ekam padam. So dvitiya rupam asti, right? No. I changed to like anuswara and parasavarna. I just copied it and pasted it, so that's a mistake. Akramsyate iti eva bhavati. Atra धन्यवाद. अत्र अवदा स्पेस् न भवति. आक्रम्स्यते इति एव भवति. काञ्चन महोदय वदतु. हाँ महोदय. मनश्चञ्चलः it will be सकारस्य श्रुत्वं भवति. मनश्चञ्चलः. मनश्चञ्चलः इति भवति. अत्र चञ्चलः अत्रापि परसवर्णसन्धिः अस्ति. चञ्चलः न्य. चञ्चलति स्पेलिङ्ग् maybe चञ्चं गतिं लतीति. सो अत्रापि भवति इति एव चिन्तयामि. अस्तु अग्रे गच्छामः. अग्रिमं करोतु. पं च अत्र अनुस्वारस्य परसवर्ण भवति. परसवर्णः भवति. उत्तमं. पञ्चः.
पञ्च इति भवति पञ्च पञ्च इति पञ्च सो अत्र अनुस्वारः अनुस्वारसन्धेः अनन्तरमेव प्राप्तं पञ्चः पदमध्ये झल् वर्णः च इति झल् वर्णः अतः मकार अनुस्वारः अभवत् तदनन्तरं वर्गपञ्चमस्य आदेशः ञकारः आसीत् अत्र पण् इति आसीत् वा पम् इति आसीत् वा इति वयं ज्ञातुं न शक्नुमः इदानीं so we have to see the vyutpatti but it's not possible for us to check it whether it is pan or pam iti agrimam rohini mahoday नमस्ते महोदय namaste सारे सारे very late. चिन्ता नास्ति वदतु गन्तुं that is gantum but this पूर्ववर्णः कः पूर्ववर्णः and the answer you will get it easily yeah that's but deriving the name of the sandhi is a bit difficult task yes पूर्ववर्णः कः मकारः मकारः अस्ति चेत् what will be the sandhi possibility अनुस्वारसन्धिः भवति मकारात् अनन्तरं झल् वर्णः अस्ति सो मकारस्य अनुस्वारः अभवत् गम् प्लस् तुम् इति आसीत् तदनन्तरं so that is अनुस्वारसन्धिः अनुस्वारसन्धिः प्रथमः सोपानः okay and then अनुस्वार followed by the so that will be परसवर्ण उत्तमं तत न इति परसवर्णः भवति गन्तुम् इति अभवत् सो धातुषु एतादृशम् एव वयं प्राप्नुमः किन्तु वयं न जानीमः तदेव गम् प्लस् तुम् इति पदमध्ये एतत् अस्ति अतः नित्यं भवति मकारात् अनन्तरं झल् वर्णः सो मकारस्य अनुस्वारः अभवत् तदनन्तरम् अनुस्वारात् अनन्तरं तकारः सो वर्गीयव्यञ्जनम् अस्ति इति कारणात् तस्य सवर्णः नकारस्य आदेशः भवति गन्तुम् अनुस्वारः परसवर्णः उत्तमं भवति अग्रिमं दु आसा विसर्ग preceded by ukaraka so the दुर्गासा दुरासा दुर् इति दुर् तदनन्तरम् आ इति अस्ति किं भवति दुरासा दुराशा इति भवति सन्धिः कः विसर्गरेप उत्तमं विसर्गस्य रेपः पूर्ववर्णः इच् परवर्णः अश् अस्ति चेत् रेपादेशः दुराशा इति भवति उत्तमम् अग्रिमं लक्ष्मी महोदय कम् प्लस् पते प्रथमम् अनुस्वारसन्धिः भवति कम् प्लस् पते तदनन्तरम् अनुनासिकसन्धिः भवति किमर्थम् इति परसवर्ण अनुनासिका अनुस्वर अधिकं वर्गीयव्यञ्जन परसवर्णसन्धिः भवति बहिः प्लस् कृतः अच् प्लस् कर्कषव्यञ्जनानि तो बहिष्कृतः सकार विसर्गस्य सकारः भवति उत्तमं बहिष्कृतः इति भवति किन्तु अत्र स्पेशल् केस् भवति बहिष्कृतः मूर्धन्यशकारः भवति अत्र सो केवलम् अत्र ककारः कर्कषव्यञ्जनमेव अस्ति अतः सकारस्य आदेशः एव भवति किन्तु दिस् अ स्पेशल् केस् वेर् इट् गेट्स् बहिष्कृतः शकारः भवति So why does that happen, Mahoday? So there's a special rule for this. So if something happens, there will be a sutra for that in Ashtadhyayi. So even minute details he notes, even for Durasha, Dushkritam, Tadrasham. So if it is, the rule is there in Sandhi book itself, I think. If you, page number 53, if you see, Avishkritam, Nishpratyuham, Dushkritam. So there are certain exemptions given there. If you see in page 53. Which book, Mahoday? Sandhi Pustake. Okay. Sandhi Pustake, page number 53.
idam avadheyam iti atra dattamasti. So certain exceptions to the sakaradesha that are given there. Agrimam Harsha Mode. Mहोदय पंडितः. So it's a pada madhye asti. So anuswara sandhi. तदनन्तरं परसवर्ण सन्धि वर्णः अनुस्वार अस्ति परवर्णः डकारः अस्ति सो डकारस्य अनुनासिक वर्णः अण मूर्धन्य अण अस्ति सो पंडितः उत्तमम् अत्र पूर्वमेव अनुस्वारसन्धिः अभवत् तद् कृत्वा एव पम् इति प्राप्तं तदनन्तरं परसवर्णसन्धिः भूत्वा पण्डितः इति भवति उत्तमम् अग्रिमं संचय so it's anuswara sandhi because अपदान्ते जल इति भवति चेत् सम it's padante so there is no necessary for jal atra hal eva so sam iti upasargah upasargasya padatvam संस्कृते उपसर्गाः अपि पदाः एव so sam is iti padam padante makarah followed by hal so makara becomes okay anuswarah and tadanantam parasavarnah sandhi so chakarasya anunasika nya bhavati so sanchaya but both roop and both sanchaya api samyak and sanchaya api samyak रूपद्वयम् अत्र भवति विकल्पेन रूपद्वयं भवति संचय संचयः इति अपि वयं वक्तुं शक्नुमः धन्यवादः so then you shouldn't write anuswara sandhi right अत्र अनुस्वारः अस्ति खलु but actually if we say here there is a reason because अत्र अनुस्वारः पूर्वमेव अभवत् किन्तु अत्र मकारः एव अस्ति तदेव अनुस्वारः अभवत् तदनन्तरमेव परसवर्णः भवति so atra pashyamah chet we don't know how this anuswara came kalu atra sam iti upasargah so if it is upasarga then why you want to it's a word even then that rule applies is it सर्वत्र भवति ग्रामम् इति अस्ति चेत् तत्रापि वर्ड एव खलु okay okay किन्तु we converted into anuswara actually speaking we know this happens very naturally just because we are learning now I am trying to emphasize that anuswara happens before parasavarna that's all we actually do that this parasavarna cannot act directly on makara it happens only on anuswara okay Akila Murthy रजः प्लस गुणः रजः विसर्ग संधि रज प्लस गुण पूर्ववर्णः कः परवर्णः कः अकारान्त प्लस वृद्धवञ्चनं so it should be uktam महोदय विसर्ग उक्तम उत्तमं गुणम् उत्तमं गुणः भवति बृहत् विसर्गस्य उत्तमं तदनन्तरं गुणः अपि भवति गुणः अग्रिमं बृहत् डमरु ततद this is jashwam बृहत् डमरु it will become बृहत् डमरुः जष्ट्वात् अनन्तरं टकार टकारयोः मेलनम् अस्ति संयोगः अस्ति टकार टकारयोः संयोगः अस्ति चेत् कः सन्धिः भवति ष्टुत्वं भवति सो अत्र ष्टुत्वमपि भवति जष्ट्वात् अनन्तरं ष्टुत्वं किं भवति
सो बृहत् इति भवति बृहत् डमरुः इति महोदय बृहत् डमरु तदनन्तरं दकार टकारयोः मेलनेन किं भवति ष्टुत्वं भवति बृहत् डमरु बृहत् डमरु इति भवति सो जष्ट्वात् अनन्तरं ष्टुत्वं बृहत् डमरुः इति भवति जष्ट्वं ष्टुत्वम् उत्तमम् इदानीं राजश्री महोदय कः प्लस् अपि कोऽपि कोऽपि विसर्गसन्धि विसर्ग उत्वं गुणम् उत्वं गुणम् उत्तमम् उत्वं गुणं पूर्वरूपमपि भवति पूर्वम् अग्रिमम् अम्बा so this will be प्रथमम् अनुस्वारसन्धि अस्ति अभवत् पूर्वमेव अभवत् अनुस्वारसन्धिं भूत्वा एव वयम् अनुस्वारं प्राप्तवन्तः तत् पश्चात् परसवर्णसन्धि so अनुस्वारस्य मकारः भवति अम्बा अम्बा अत्र so I was trying to find out whether it is an or im but it is beyond our level right now, so I am deleting that step. So we'll whenever we study Paniniya Vyakaranam, that time we'll try to understand, but this time it will be overload if you try to go whether it is in or im, because pada madhye ched it can be nakara or makara, anything followed by jhal. So let us leave that now. So it happens when jhal comes. Agreement? Kanchan Mहोदय महोदय मृत्युञ्जयः मकारस्य अनुस्वार भूत्वा परसवर्णः भवति मृत्युञ्जयः उत्तमम् अत्र विकल्पेन भवति वा नित्यं भवति वा नित्यं पदं वा मृत्युञ्जयः it's a समस्तपदं मृत्युं जयति इति मृत्युञ्जयः किन्तु अत्र मृत्युं जयति जयः so विकल्पेन it can be जयः इति पदं नास्ति I think it समासातः नित्यं भवति नित्यमेव भवति किमर्थम् इत्युक्ते जयः इति नास्ति समस्तपदम् इति कारणात् अत्र सन्धिः नित्यं भवति अग्रिमम् मन्दिरम् अत्र अपि अनुस्वारस्य परसवर्णः भूत्वा मन्दिरम् परसवर्णः सन्धिः भूत्वा मन्दिरम् इति भवति इदानीं रोहिणी महोदय अतः गतिः अतो गतिः उत्तमम् विसर्गस्य उत्वं गुणः अपि भवति अग्रिमम् नंस्यति अनुस्वारसन्धि नंस्यति that's it just नंस्यति नंस्यति कः सन्धिः अनुस्वारसन्धि अनुस्वारसन्धिः तदनन्तरं परसवर्णः भवति वा सो मकारात् अनन्तरं झल् वर्णः अस्ति पदमध्ये सो मकारः अनुस्वारः भवति अनुस्वारात् अनन्तरं सकारः अस्ति सकार डस् नाट् हाव् अ सवर्ण सो इन् परसवर्ण सन्धि इट् इस् एदर् वर्गीय व्यञ्जनम् और यवल सो सकारः शकारः सकारः तेषां ग्रहणं ह रेपः एतेषां ग्रहणं परसवर्णे न भवति अतः अत्र परसवर्णसन्धिः न भवति केवलम् अनुस्वारसन्धिः एव भवति नंस्यति इति एव भवति अग्रिमं लक्ष्मी महोदय यशांसि प्रथमं पदमध्ये अस्ति
तो see, okay. अनु स्वरसन्धिः भवति अनुस्वरसन्धिस्य द्वितीयनियमः यशान् नकारस्य स्थाने अनुस्वारः भवति यशांसि सम्बन्ध प्रथमं परसवर्णः भवति वा परसवर्णः न भवति सकार आदेश परवर्णे अग्रे सकारः अस्ति परवर्णे तस्य सवर्णः नास्ति इति कारणात् अनुस्वारः तादृशमेव तिष्ठति अग्रिमं सम्बन्ध प्रथमम् अनुस्वरसन्धिः भवति सम् प्लस् बन्धः तदनन्तरं अनुनासिकसन्धिः भवति सम्बन्धः अनुस्वारसन्धेः अनन्तरं परसवर्णसन्धेः भवति अनुस्वार अधिकं वर्गीयव्यञ्जन तद्वर्गस्य पञ्चमवर्णः मकारः अस्ति सो सम्बन्धः इति भवति उत्तमम् अत्र विकल्पेन रूपद्वयं भवति सम्बन्धः इति द्विधा अपि वयं लेखितुं शक्नुमः अग्रिमं हर्षा महोदय महोदय उत् अधिकं लिखितं so प्रथमं जष्ट्वं भवति मृदुवर्णः अस्ति चेत् तकारः पर्यन्तं मृदुवर्णः अस्ति चेत् उद् लिखितं तदनन्तरं दकार अस्ति चेत् तदधन परसवर्णस्य द्वितीयः नियमः तवर्गात् अनन्तरं लकारः अस्ति चेत् ल भवति लकारस्य आदेशः भवति उल्लिखितं भवति एकनिमिषं प्रदर्शयामि सो एषः नियमः तवर्गात् अनन्तरं लकारः अस्ति चेत् लकारस्य आदेशः भवति सो प्लस् लिखितम् उल्लिखितम् इति भवति धन्यवादः उत्तमं महोदय अग्रिममपि करोतु अत्र जष्ट्वम् अपि अन्तर्भवति जष्ट्वं प्रथमं भवति एव अग्रिमं करोतु ओके इङ् अधिकं गीतः so it's anuswara is already there and gakara is there so parasavarna कवर्गस्य अन्तिम अनुनासिकः अङ्ग इति भवति सो इङ्गितः उत्तमम् धन्यवादः किल महोदय मुम् अधिकं चतिः मुञ्चतिः this is विसर्गः नास्ति अत्र क्रियापदं मुञ्चति मुञ्चति this is basically anuswara sandhi plus next this parasavarna sandhi happens cha cha ja ja nya उत्तमम् अत्र नित्यं भवति वा विकल्पेन भवति वा नित्यं भवति नित्यं भवति पदमध्ये अस्ति अतः नित्यं पदमध्ये अस्ति अतः नित्यं भवति अग्रिमं शां प्लस् तः तदन शान्तः इति भवति this also same महोदय अनुस्वारा and the parasavarna उत्तमम् अत्र शम् इति धातु so this sham due to some reason became sham so atra makara became anuswara the second rule of this anuswara sandhi here we can at least guess whether it is na or ma it's ma iti vayam uham kartum shaknumah so atra anyatra it is difficult to guess agrimam rajashri mहोदय अत्र सन्धि विच्छेदं करणीयम् उष्ट्रः इति सन्धेः अनन्तरं प्राप्तं पदम् सन्धि विच्छेदं वा
के वर्णाः सन्ति इति दृष्ट्वा ऊहां करोतु. Sh and we have to break there. उत्तमम्. Sh and ta. उत्तमम्. So sh. So if sh and ta are involved, what sandhi it would be? Shtutvam. Shtutvam. So ta asti chet, what would be the other letter? Ta means it should have been ut plus traha, is it? So where does the adesha happens, in takara or shakara? Ush plus traha kalu. So shakara takara ta vargasya yoge shakara ta. No, the shakara must have been something else. So this shakara can be this ekanamsham. No, it should be u plus sa, I think. Can be the other way also. Yeah, sa, it could be sa. Either it can be us plus ta, or ush plus ta. Or Ush plus tra. Ush plus tra. Or us plus tra. Correct? Yeah. So the answer is ushtra, this one, first one. So this is difficult to guess because it's padamadhye. There is no choice. We don't have the pratyaya jnanam also, so we cannot decide which one is correct. So atra this is based on with practice only we get this. So as you said, there are two possibilities: shakara takara or sakara takara. Either way it can be ushtra or ushtra, but this one is the correct one. This we can gradually understand with practice only. Ushtra. Agree, ma'am? No, how can it be takara shanta? First one, how can that be? Ush tra. Okay. Atra kim bhavati? Ush it plus ir, correct? Yeah, but ta won't become takarasya sthane takarah adeshah bhavati. Oh, right. Okay. So among the sha and ta, takara is the weakest, so takarasya sthane takarasya adeshah bhavati. Ushtraha iti. Agree, ma'am? Dandaha, this is anuswara sandhi. Pratamam bhutva parasavarna sandhi. Danda. Atra nityam bhavati. Uttamam. Agre Kanchan Mहोदय. महोदय अंशः अनुस्वार. It will remain same only. Anuswara sandhi eva. Anuswara sandhi eva. Atra anuswara sandhi eva abhavat. Tadanantaram parasavarnah na abhavat. Kimartham? Shakara asti tatra. So atra पूर्वं किम् आसीत्, मकारः वा नकारः वा इति वयं ज्ञातुं न शक्नुमः. किन्तु अत्र अनुस्वारसन्धिं भूत्वा एव अंशः इति प्राप्तं. तदनन्तरं परसवर्णसन्धिः न भवति. किमर्थम् इत्युक्ते शकारस्य सवर्णः नास्ति. Agree, ma'am? Payamsi. I think I have given that. Atrapi anuswara sandhi eva nityam. Parasavarna na bhavati karan sakarasya परसवर्णः भवति वा? न भवति न महोदय. अत्र पयान् प्लस् सि इति एव. पयान्. Actually we have to सन्धि विच्छेदं करणीयम्. अत्र पयान् प्लस् सि पयांसि इति भवति. पयान् नकारस्य अनुस्वारः भवति. नकारस्य अनुस्वारः भवति. पयान् प्लस् सि. सो नकारात् अनन्तरं झल् अस्ति इति कारणात् अत्र अनुस्वारः भवति. अनन्तरं सकारः अस्ति इति कारणात् अत्र परसवर्णः न भवति. अस्तु महोदय. रोहिणी महोदय. समुज्जयं पूर्ववर्णः कः, परवर्णः कः? पूर्ववर्णः तकारः
Chakaraka. Samujjaya. I don't get it. You told the answer. If you say it quickly, then you will get the answer. Samuchayam. Samujjaya. Samujjaya. चकार चकारयोः मेलनम् अस्ति चेत् कः सन्धिः? Samunjayah. चकार चकार. Okay. त च अस्ति चेत् श्चुत्वं भवति. Okay. Samujjaya. Samujjaya. समुच्चयम् इति भवति. Samujjaya. तकारात् अनन्तरं चकारः. सो तकारस्य क्रमशः प्रथमवर्णः च समुच्चयम् इति भवति. Samujjaya. सो अत्रापि वयम् एतत् अग्रे पठामः. चर्त्वसन्धिं कृत्वा तदनन्तरं जष्ट्वं भवति वा कथं तद् एतादृशम् अभवत् इति वयं चर्त्वसन्धिं पठित्वा तदनन्तरम् एतस्मिन् विषये पठामः किञ्चित्. अत्रापि प्रथमं जष्ट्वं भवति एव, तदनन्तरम् अन्यसन्धिं कृत्वा पुनः तकारः भवति, तदनन्तरम् इट् बिकम्स् च. सो विल् कम् टु दट् लेटर्. अग्रिमं Kampaniya. Kampaniya. That will be Anuswara something. अनुस्वारः पूर्वमेव अभवत्. Okay. So then अनुस्वारात् अनन्तरं पकारः अस्ति, किं भवति? मकारः भवति. कम्पनीय इति भवति. सो कम्प् धातु वयं पश्यामः चेत् वयं कम्प् so kanp iti bhavati. So in the vyutpatti we see the nakara, then nakara gets converted to makara because of this anuswara. This nakara gets converted to anuswara, then because due to the anuswara sandhi, and this anuswara once again gets converted to makara because of the parasavarna. So in few places usually it is nakara. Atra pashyantu. So see in between somewhere iti nakarasya agamanam bhavati. Kamp iti dhatu. So because of a sutra you get nakara, and then see the last two steps, that is where we our sandhis are happening. So kanp plus a, so kamp followed by it becomes kanp becomes kamp, then again kamp. So vyutpattim pashyamah chet dhatu rupeshu bahutra bhavati. Atra originally nakara, then it gets converted to anuswara, then once again to makara. So this anuswara to makara is parasavarna. Parasavarna. This one, this in to anuswara is anuswara sandhi, then im anuswara to makara is parasavarna. Mahadaya, then it should be kam plus pate no Mahadaya, but it is kam plus te. So how? Kutra? No, the last one, there in the Ashtadhyayi Mahadaya, and the third step, it is kamp plus te. Atra pashyatu. In the third one, Mahadaya, the third one. After kan plus a plus te, the next step is kamp plus te. But if it is kam plus pate only, no, we should do parasavarna. तादृशमेव भवति खलु. So so within the pada madhye it can happen anywhere when it is jal. It's not necessary that it's a pratyaya or something. It can be within the dhatu itself. So for that, to understand that, we have to go in detail about the sutras one by one. There are a lot of, see how many steps kampate, for that one word kampate. Exactly, that's the only thing I was counting, Mahodaya, how much it is taken place for one word. Even before that we don't know. See here kapi iti asti. So this is the actual Aupadeshika Rupam. From that we got this kamp, and from that we are getting these many steps. So it's not possible to understand that. Just I am trying to explain the last two steps.
Atra Anuswaraha and Anuswara Sandhi and Paravasavarana, they go together. In the Yati Vayam Yutpattim Pashyamaha, Tadaeva Vayam. So nothing happens without a reason. So no one can put anything in between. It's impossible. So they say like interjunctions and all, right? Idai chergaliti vadanti. Tadrisham Samskrita Bhashayam kutrapi kartum na shaknumaha. Because without knowing anything, we cannot add anything just like that. It's very logical and mathematical. अस्तु अग्रे गच्छामः. तस्याः अवसरः रोहिणी महोदय कृतवती खलु. कम्पनीयः इति भवति. इदानीं लक्ष्मी महोदय भवत्याः अवसरः. company अप् प्लस् जः पदान्ते वर्गीयव्यञ्जनम् अधिकं मृदुव्यञ्जनम् अब्जः जस्त्वसन्धेः भवति. उत् प्लस् नायकः प्रथमः उद् नायकः जस्त्वं भवति वर्गीयव्यञ्जनं प्लस् मृदु. तदनन्तरं उन्नायकः अनुनासिकसन्धिः भवति. उत्तमम्. उन्नायकः प्रथमं जष्ट्वं तदनन्तरम् अनुनासिकः. अग्रिमं हर्षा महोदय. आं महोदय. उत् लेखः प्रथमं जस्त्वं भवति. उद् लेखः तदनन्तरं परसवर्णः भवति. तृतीयनियम उल्लेखः. उल्लेखः उत्तमम्. अग्रिमं तत् नाम. सो प्रथमं जस्त्वं भवति. तद् नाम तदनन्तरं अनुनासिकः भवति चेत् तन्नाम. जष्ट्वम् अनुनासिकसन्धिः भवति. उत्तमम्. अग्रिमम् अखिला महोदय. Nam plus dati. Anuswara. अनुस्वारः पूर्वमेव अभवत्. Then tatadana परसवर्णसन्धि नन्दति. नन्दति इति. अत्र नित्यं भवति वा विकल्पेन भवति वा? नित्यं भवति. उत्तमम्. अग्रिमम् अच् प्लस् आदेशः अज् प्लस् आदेशः जष्ट्वम् अजादेशः. उत्तमम्. अजादेशः इत्युक्ते स्वरस्य आदेशः इति अर्थः. अग्रिमं राजश्री महोदय. संरक्षकः अनुस्वारसन्धि. तदनन्तरं no, will it be anuswara sandhi first? Samrakshakah anuswara makarah. So makara becomes anuswara, then it is followed by repa. Okay, yeah, la. So it becomes la. Salrakshakah. So repa does not have a counterpart, savarna counterpart. So atra samrakshakah iti bhavati. इति न भवति. किमर्थं? रेपः अस्ति खलु. रेपस्य सवर्णः नास्ति. सो वर्णसवर्णसन्धिनियमम् इति पश्यामः. तत्र वर्गीयव्यञ्जनं तदनन्तरं यवळ. सो अत्र र इति एव अस्ति. सो संरक्षकः इति एव भवति. अनुस्वारसन्धिः एव भवति. तदनन्तरं परसवर्णः न भवति. किमर्थं? रेपस्य सवर्णः नास्ति. So it remains as tadasha samev anuswarah. Agreement? Can you show the parasavarna rules again? So anuswara when followed by vargiya vyanjanani, then yavala. Okay. This is the first rule, and the second rule is ta varga followed by la.
लकारः सो अत्र स श स रेपः ह एतेषां ग्रहणं न भवति सिम्पल् रीजन् इस् दे डोण्ट् हाव् अ सवर्ण अग्रिमं प्लस् लासः प्रथमं जष्ट्वं भवति उद् लासः अनन्तरं परसवर्णसन्धि परसवर्णसन्धिः उल्लासः जष्ट्वम् उल्लासः परसवर्णसन्धिः अग्रिमं किं प्लस् करः किं करः this will be only anunasika no anuswara sandhi अनुस्वारसन्धिं भूत्वा एव अग्रे अनुस्वारः अभवत् तदनन्तरं then parasavarna sandhi परसवर्णसन्धिः अत्र नित्यं वा विकल्पं वा नित्यं भवति सो पूर्वमेव यदि अत्र किं करा इति पश्यामः तत्रैव अनुस्वारसन्धिः अभवत् तदनन्तरं परसवर्णसन्धिः भवति काञ्चन महोदय महोदय मन्यते अत्र महोदय सन्धि नास्ति न मन्यते बहु उत्तमं किमर्थं मन् पदमस्ति सो पदमध्ये नकारः अस्ति there is possibility of becoming anuswara why not it's happening think because it is a pratipadikam or something no it is happening padamadhye so actually it will be a pratipadikam or a dhatu that's not a problem yashansi iti asti kalu tatra pratipadika roopam kampate ityadishu sthaneshu dhatushu bhavati so whether it is pratipadikam or dhatu nakara and makara within a padam they get converted to anuswara when followed by jal is ya jal varna no ya iti jal varnah nasti so atah eva atra sandhi no atra anuswara sandhiः न अभवत् केवलं मन्यते इति एव तिष्ठति अस्तु महोदय so if it is followed by any other than anything which comes under the category of jal then it gets converted to anuswara अग्रिमं संकरः अनुस्वार भूत्वा परसवर्ण भवति संकरः शङ्करः इति भवति उत्तमम् अत्र नित्यं वा विकल्पं वा नित्यं भवति उत्तमम् किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु Nowadays, most confusing to remember all this. Definitely. It's part of the Sundays. No time to revision for to do revision. Just going with class. If I miss one class, that's all gone. Yeah, you better. I will suggest write all the rules and take a printout or write it in a paper and keep going over it whenever you find time. I'm not able to keep up with homework also. I'm lagging. I don't submit at all. So I'm like, I don't know. Becoming tougher. So कृपया एकं printout स्वीकुर्वन्तु. Whenever you do sandhi, you can have it. You can have the printout right in front of you and try to think what are the patterns. Then only it's not that easy to get clarity in the beginning itself. It's really this hal sandhi vishaye nischayena kleshah bhavati eva. This pattern of Tuesday and Thursday is good for recollecting and practicing, but no time to finish homework on time because of so many other grihatashrama duties and work. Satyam nischayena very difficult because at least after receiving the homework key try to revise at least once with the key.
Rather than writing takes a lot of time. If you're not able to spend, if you're able to spend time with homework, that is good. Kripaya kurvantu. If you don't have time, at least open the key, keep it aside, and open the question also. Just like that, we do the Abhyasa Varga. Try giving the answer on spot and check it. That will take not more than 10 minutes. So that is easier. If you write the homework, it will take definitely half an hour or 40 minutes or whatever. So if you try to do the Sandhi like impromptu, then at least you can gain some time. So this is like this is the Adama Pakshe Aham Vakshyami. Yadi Kartum Shaknuvanti Kripaya Kurvantu. Adama Pakshe Samayaha eva nasti chet Kripaya etat Kurvantu Nishayena. Because Sandhi Vishaye once you leave it, it will totally go, it will evaporate and go somewhere. Slowly it's going. Till just now I was kind of okay. Now I've not done homework 4 weeks, so I'm gone. December holidays are coming. I don't know how I'm going to. As it told, Prashnaः सन्ति चेत् पृच्छन्तु किमर्थं रेकार्डिङ्ग् चलति. Okay, and thanks because even though we asked the same question for 2 or 3 times, you patiently answered it. So really thanks. Yes, it's very patient. अस्तु वयं कक्षां समापयामः. तदनन्तरं किमपि अस्ति चेत् पृच्छन्तु. लक्ष्मी महोदय कृपया शान्तिमन्त्रेण समापयतु. वदतु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मां कश्चित् दुःखभाग् भवेत्. शान्ति शान्ति शान्तिः. श्रीगुरुभ्यो नमः. हरिः ओम्. धन्यवादाः. धन्यवादः धन्यवादः महोदय. धन्यवादः.